सहनावतु सहनौ भुनक्तु सह वीर्यंकरवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। नाम संकीर्तनम यस्य सर्व पाप प्रणाशनम प्रणामो दुःखशमनस्तम नमामि हरिं परम। नमस्कारः, स्वागतम। अद्यतनी कक्षा वर्तते त्रिंशदुत्तरचतुश्शततमी 433 क्लास, यत्र श्रीमद्भगवद्गीता संग्रह पठ्यते अस्माभिः। मन्ये एतावत् पर्यन्तम् एकोनत्रिंशत् श्लोकाः पठिताः सन्ति अस्मात् एतस्मात् पुस्तकात् ग्रन्थात् संग्रह ग्रन्थात् एकोनत्रिंशः श्लोकाः पठिताः सन्ति। एकोनत्रिंशत्तम श्लोकस्य श्लोके आधारितः अभ्यासः त्रयोविंशतिः त्रयोविंशतितमः अभ्यासः वयम् अभ्यासः अस्माभिः क्रियमाणः वर्तते। एतस्मिन् अभ्यासे तत्र एकादश अंशाः सन्ति, प्रायः सप्त वा अष्ट वा दश वा अष्ट अंशाः भवन्ति, परन्तु अस्मिन् त्रयोविंशतितमे अभ्यासे एकादश अंशाः सन्ति। एकादश अंशेषु अस्माभिः षड् अंशाः गतकक्षायां कृताः सन्ति। अद्य तु सप्तम अंशम् आरभ्य वयं कुर्मः अभ्यासं कुर्मः। सप्तमांशः श्रीनिवास विसन्धिं कुरुत इति। सो वी हव् डन् औट् आफ् 11 पॉइंट्स् हियर् 6 पॉइंट्स् हव् आलरेडी बीन् डन् इन् दि एक्ससैज् नम्बर् 23 सेवन्त् ओवर् टु सेवन्त् श्रीनिवास रजः ब्रेकिङ्ग् सन्धिः इतः ततः कृष्णः तथा कृष्णस्तथा अर्जुन अर्जुनस्तदा इज़ इक्वल टू अर्जुनः तदा। एव्रीवेर विसर्ग संधि इज़ कमिंग, विसर्गस्य सकार नो विसर्ग लोप संधि इज़ कमिंग। तम इति तमः इति तम इति तत एव पुस् किं तत् पुरतः पुरत आयाति पुरतः आयाति। अर्जुन उवाच अर्जुनः उवाच इति एतानि चत्वारि उदाहरणानि तत्र विसर्गलोपस्य उदाहरणानि, उपरि उदाहरणानि विसर्गस्य सकारत्वम्। इदानीम् अष्टमांशः समाधत्त आन्सर् दीस् गुणाः कं निबध्नन्ति, हूम् डू दि क्वालिटीस् बैण्ड्, देहिनम् देहिनमेव खलु न कं निबध्नन्ति, देहिनमेव गुणाः देहिनं निबध्नन्ति। गुणाः के सन्ति, वाट् आर् दि गुणास्? सत्वं रजः तमः। गुणाः सन्ति सत्वं रजः तमः, एते त्रयः गुणाः। गुणाः कुतः सम्भवन्ति, वेर् डू दीस् क्वालिटीस् कम् अबौट्? प्रकृत्याः अथवा प्रकृतेः प्रकृत्याः, दीस् कम् फ्रम् दि नेचर्। गुणाः प्रकृत्याः सम्भवन्ति, दे आर् ओरिजिनेटेड्, दे ओरिजिन् देर् ओरिजिन् ईस् प्रकृति। सम्भवन्ति नाम सञ्जायन्ते, गुणाः प्रकृत्याः जायन्ति। गुणाः देहिनं कुत्र निबध्नन्ति, वेर् डू दि क्वालिटीस् बैण्ड् दि एम्बोडिड् सोल्? देहे गुणाः देहिनं देहे निबध्नन्ति, देहिनम् आत्मानं देहे स्वदेहे एव निबध्नन्ति गुणाः। महाबाहुः कः अस्ति, हू इस् डिस्क्रैब्ड् एस् महाबाहु मैटि आम् अर्जुनः। सो रेपिड्लि समप् श्रीनिवास् कं देहिनं गुणाः हूम् अव्ययं नो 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 अव्ययम् इस् अब्जेक्टिवल् टु देहिनम्, अव्ययं देहिनं। गुणाः के सन्ति,
सत्वम तम गुणाः कुतः संभवन्ति प्रकृत्याः गुणाः देहिनं कुत्र निबध्नन्ति देहे बाहु महाबाहु कः अस्ति अर्जुनः इदानीं नवम अंशः यथोदाहरणं विग्रहं विग्रहवाक्यं वा लेखनीयं महाबाहु इति उदाहरणस्य महान्तौ बाहु यस्य सः महान् महान्तौ बाहुः बाहु इति यतो हि प्रत्येकं मनुष्यस्य तत्र द्वौ एव बाहु भवतः महाबाहु इति एकवचने बहुव्रीहिसमासः एकवचने भवति परन्तु विग्रहवाक्ये महान्तौ बाहु यस्य सः इति एवमेव महाभुजः महान्तौ भुजौ यस्य सः पुनः महान् कम्बुः यस्य सः कम्बुग्रीव कम्बु सडन्ली ऐ एम् आल्सो गेटिङ्ग् कन्फ्यूस्ड् ग्रीव इस् नेक् वेट् ए मिनिट् महाकम्बुः या विल् गो टु दट् बट् से दि विग्रहवाक्य महान् कम्बुः यस्य सः महाकम्बुः इट् बिकम्स् कम्बु ओन्लि नेक्स्ट् यु टेक् नेक्स्ट् ग्रीवशब्द इस् महति महती ग्रीवा यस्य सः महाग्रीवः महा कम्बु नाम तत्र ज्ञायते मया परन्तु नेक् ओन्लि महाकम्बुः नेक् ग्रीवा ग्रीवा आल्सो मीन्स् नेक् महान् कम्बुः वन् हू हेस् गाट् ए ग्रेट् नेक् महाकम्बु कम्बु कम्बुग्रीव But both are reasons. It has nanarthas. Kantha is there, no? No, no. Kambuhu, kambu. It is also trilinga. No. A conch shell. I think it is used in the sense of kambugrivaha means one who has a neck and which sounds, whose voice sounds like a conch shell. Conch shell. Kambu. A person who has got a neck which is, sounds like conch. That is kambu. सो ग्रीवा इस् नेक् ओन्लि नो महति ग्रीवा यस्य सः महाग्रीवः स्त्रीलिङ्ग स्त्रीलिङ्ग आकारान्त स्त्रीलिङ्ग लता महति महति ग्रीवा ओन्लि महाग्रीवः ग्रीवः ओन्लि इर्रेस्पेक्टिव् आफ् जेण्डर् इट् बिकम्स् यस्य सः इस् देर् न इफ् इट् वर् स्त्रीलिङ्ग यस्याः सा महती ग्रीवा यस्य सः महाग्रीवः इति हयग्रीवः वत् यु नो द वर्ड् हयग्रीव हयग्रीव हयस्य ग्रीवा इव ग्रीवा यस्य सः द वन् हू हेज़् हूस् नेक् इस् लैक् दट् आफ् दि हार्स् हार्स् नेक् हार्स् फेस्ड् हयग्रीव इस् हार्स् सो लम्बकर्णो नेक्स्ट् कर्णशब्द इस् पुल्लिङ्ग कर्णौ यस् गिवन् लम्बौ लम्बौ लम्बः लम्बौ लम्बाः अकारान्त विशेषणशब्द लम्बौ कर्णौ यस्य सः लम्बकर्णः मीन्स् लाङ्ग् इयर्ड् सिमिलर्लि लम्बोदरः लम्बं हियर् उदरं शब्द उदर स्टमक् विनायक लम्बम् उदरं यस्य सः लम्बम् उदरं यस्य सः पीनोदरः स्टौट् नो बल् पीनम् उदरं यस्य सः पीनोदरः पीन मीन्स् स्टौट् बल्कि बल्कि स्टमक् लम्बोदर आल्सो मीन्स् सेम् थिङ्ग्
Lambodara means protruded stomach. Peena means very stout stomach. Both mean almost same. More are there? Some more are. Ka is there. We have to write Srinivas about this. Mahayashaha is equal to? Because Yashas Shabda is Trilinga, you know, Sakaranta. Yashaha, Yashasi, Yasham Si. So Mahat, see, you have to watch here the, how the Mahat Shabda is used with gender wise. Mahantau Bahu, Bahu being Pulinga. Griva being Strilinga, Griva Shabda Hastrilinga Shabda Hastikalu. Ataha, Mahat Shabdasya, Mahati iti Prayoga Krutaha Tatra. Idanim Napumsakalinga Shabdaha. Ayam Yashas Shabdaha. Ataha Mahatiti. Ita Puram Mahat. No, Mahat did not come in Napumsaka. Lamba has come, Pina has come. So Mahat Yashaha Yasya Saha. Maha Yashaha. Paradu. Here you get Dirga. Maha Yashaha doesn't come. Yashaha Maha Tejaha. There Dirga comes by special rule there. Similarly, Mahatapaha is equal to Mahat Tapa. Tapas also Napumsakalinga. Mahat Tapaha Yasya Saha Mahatapaha. Mahatejaha. Mahat Tejaha Yasya Saha Mahatejaha. Tejas Shabda also, like that. What is your doubt? Tapaha, right is Tapaha. That is a usage is there, special rule is there for that. In Sakaranta, Prathama Vibhakti, you get Dirga here. Irregular. Not regular noun this is. Otherwise, as per our, what we are studying, there are so many exceptions in Sanskrit. Don't take Sanskrit is that easy. Exceptions are there. Since I can tell, but we are not going to detail. Nowhere we are quoting rules in this book. Because that will create a kind of, not confusion, scare the students. Oh, so many rules are there. Just observe. Mahayashaha, Mahatapaha, Mahatejaha. These are all ending in Dirga, Prathama. Similarly, Manas. Mahat, Manaha, Yasya, Saha. Mahamanaha. Now, Dashamamshaha. Koshtakastha Shabdasya Uchita Prayogena Rittasthanam Purayata. Now, that is a choice is given. Gunaha Prakrityaha Sambhavanti. That is. Prakriti Shabda is used in Shasti year. I mean, Panchami. Panchami and Shasti both are same. Prakrityaha Prakrityaha. Nadyaha. Very simple. Panchami only everywhere you have to use. Nadyaha Sambhavanti. Parvatat. Panchami you have to use. Nadyaha parvatat sambhavanti. Prajaha. Prajapatihi. Now again here, this pati shabda in samasa becomes regular like kavi shabda. Not, if you take pati shabda, shasti or panchami would be patyuhu. Patihi pati patayaha patim pati pati patin patya pati. Patye, patyuhu, patyuhu. Like that it goes. Then patau it becomes. But in samasa, it becomes kavi shabda like. Rajan shabda also like that. Raja, rajanau, nakaranta. Rajanaha, rajanam, rajanau, ragnaha, ragna, rajabhyam, rajabhihi, etc. It goes. It has its own root. Nakaranta, pullinga, rajan shabda. Ragnaha, Ragnaha, Rajani, Ragni, two forms are there in Saptami. But when Rajan Shabda is used in with another word in compound, Samastapadam, Yada Rajan Shabdaha, Samastapadatvena Prayujyate, Tada Rajan Shabdaha, Akaranta Shabdavat. Maharajaha, Maharajam, Maharajena, Maharajaya. Maharagne, you don't say Ragne, otherwise if you take separately Ragne, Maharajasya, Dasharathasya,
not if you take rajan shabda separately vyasta pada rajnyah it becomes samasta pada maharajasya so where they came prajapati kavi shabda kavi pati if you take pati by itself patyu who it becomes prajanam pati hi prajapati hi tasya prajapati hi okay prajapati hi prajah prajapati hi jayanti that's understanding is people are born from prajapati then ganga himalaya prabhavati pakshi andat upadyate that is all simple so panchami sarvatra प्रकृतिया पंचमी पर्वतात पंचमी प्रजापति पंचमी हिमालयात अंडात अंतिम एकादशम निम्नलिखित प्रातिपदिकानि प्रयुज्य नो दिस इज योर फेवरेट सब्जेक्ट कतिचन वाक्यानि लिखत ट्राई श्रीनिवास ट्राई What is the first one? Tamas. Tamas. You can take the ready-made prayer, Vedic prayer. Tamas. Tamas. That's all. Tamasoma jyotirgamaya. Asatoma sadgamaya. Mrityorma amrutangamaya. Tamasaha panchami. Shashti. Tamas shabda. Tamaha tamasi tamamsi. Tamasaha from tamas. Andhakarat. ज्योतिर्गमय तमसो तमसः तमसः बिकम तमसो फॉलोड बाय सॉफ्ट कॉन्सोनेंट मा तमसो मा तमसः मा माम ज्योति गमय यू टेक मी टू लाइट ओ गॉड लीड मी फ्रॉम Lead me from darkness to light. Mrityoho from mrityu amrutangamaya. Lead me to amrutattva, immortality. And what is that? Asatoma, asataha from non-existence. Sadgamaya to existence. From non-eternity to eternity. That's the prayer. So tamas. Otherwise, tamaha prakrutyaha ekaha gunaha. Tamaha प्रकृत्याः एकः गुणः अस्ति तमस इज वन क्वालिटी ऑफ द नेचर बिकॉज वी हैव सत्व रजस तमस इज देन सो दैट इज ए रेडीमेड सेंटेंस व्हाट यू हैव डन तमसोमा ज्योतिर्गमय बट हियर यू कैन से तमः प्रकृत्याः एकः गुणः नेक्स्ट देहिन नकारांत पुल्लिंग देहिन शब्द द एम्बॉडीड सोल देही देहे वसति ट्विस्टेड देयर ओनली देही देहे निवसति वॉन्ट मेक एनी देही देहिन देहिनो अस्य यथा देहे कौमारं यवनं जरा तथा देहांतर प्राप्ति धीरस्तत्र न मुख्यति गीता सेकंड चैप्टर देहिनः अस्मिन् यथा अस्मिन् देहे देहिनः देहे देही कुत्र वर्तते देहे वर्तते अस्य देहिनः अस्मिन् देहे यथा कौमारं यौवनं जरा भवन्ति तथा देहांतर प्राप्तिः अन्यः तत्र देहांतर प्राप्ति ही अन्य देहांतर में ग्रामांतर लाइक अन्य देह प्राप्यति अन्यम अन्यत शरीरम प्राप्यति तत्र धीरः न मुह्यति धीरः न मोहितः भवति तत्र मुग्धः न भवति इति धीरः जानाति एतद् शरीरम यदि जीर्णं भवति चेत् त्याज्यम्
अन्यत् शरीरं स्वीकरणीयम्। सो देही देहे वसति इति अन्यदेकं प्रयोगं कुर्मः, अन्यं प्रयोगं। देन् महाबाहु श्रीनिवास, अर्जुनः महाबाहुः इति वर्णितः, अर्जुनः महाबाहुरिति वर्णितः, कीर्तितः। अर्जुन इज स्पोकन ऑफ एज महाबाहु। प्रकृति, प्रकृति ही एव प्रकृतिरेव माया इति उच्यते, प्रकृतिरेव माया इति उच्यते। प्रकृति ही ईश्वरस्य शक्ति ही, अन्यत् वाक्यम्, प्रकृति ही ईश्वरस्य शक्ति ही, गुणमयी, गुणमयी प्रकृति ही ईश्वरस्य शक्ति ही। रजस, रजः अपि एकः ओ गुणः प्रकृतेः, प्रकृतेः अथवा प्रकृत्याः रजः अपि एकः गुणः अस्ति। यथा तमः एकः गुणः अस्ति, रजः अपि प्रकृत्याः अन्यः गुणः, अथवा रजः प्रकृत्याः द्वितीयगुणः, तमः प्रकृत्याः तृतीयगुणः, सत्वं प्रकृत्याः प्रथमगुणः। सो दीस् मस्ट् बी रिटन् ऐ सपोज़ फ्रम् वेर् नैन नैन् अभ्यास 23 रैट्। Yeah, 23 originally, 24 correction we have made already. Trayovimshah abhyasah. Srinivas will do correction also here. 24, not 23. Clarity. Now, point 8, Amsha? Navam Amsha, okay. Tell me. Number of items to be covered, so 9, 10, 11. Oh. Okay, we'll start from here. One, two, what is? Two. That is, ka is also there here. Mahanto. We have to give the vigraha vakya. Yeah. Mahanto. Bhujo. Yasya saha. You remember I told you to understand Bahuvri, you come from right to left. Saha, he, yasya, who has bhujau, arms, mahanto, great. He who has got the bhuja, great bhuja, so mighty armed. Next, three. So we have to write only the samasa. Likewise, fourth one. Mahagriva. Fifth one, Lambakarma. Lambo. Oh, vigraha vakya. Karma is already given. Lambo dash. Lambo dash. Yasya saha. What is given? Lambam udaram. We have to write. Lambam udaram yasya saha. Seven. Ino daraha. Is it changing to ka? No. Seven. Ino daraha. Pinam. Already given dash.
Pina is given. Yeah, Pina is given. Dash. Oh. Udaram. Udaram. Yes, yes, sir. So this is over, sir. Ka. This part. Next. Oh, sir. Tenth. Okay, we'll take care. Oh, this draw. Norman, regular 10. One is only Gunaha Prakrutiyaha Sambhavati. Then dash, Nadiyaha, dash. Dash, Parvatat. Parvatat Sambhavati. Parvatat. Parvatat Sambhavanti is given. Yeah, right. Three. Dash. Prajapati. This is usage, huh? I think we'll change color here. This is ready made. This is, no, I don't want this. We'll write that simple sentence. Tamaha ekaha ekaha prakrutyaha gunaha. Oh, this increase. Two. Number two. Dehi. Is it visible? Ink is not good. Dehi, dehi, vasati. Now it is fading away. Or I will use blue. Blue is here. Blue. This is very, very pale.
देहे निवसति. नेक्स्ट श्रीनिवास. ग्रीन चल महा अच्छा अर्जुन अर्जुन बाहुरिति उच्यते उच्यते महाबाहुरिति उच्यते. नेक्स्ट वी हैव ओनली फोर कलर्स ना. हाँ प्रकृति ही शक्ति और रजा प्रकृत्या read. You can read. Nine part ka number two. Mahato bhujo yasya saha. Mahabhuja. Number three. Mahakambuhu. Maha. Vigrava ke is given. Mahan kambuhu yasya saha. Number four. Mahagrivaha. Mahati griva yasya saha. महाग्रीव. ओके योर आंसर्स ऑन रीड. लंबौ कर्णौ यस्य सः लंबं उदरं यस्य सः. नंबर 7 लंबं उदरं महान. लंबं इज गिवन. इट्स नॉट लंबं पीनोदरं. ओ पीनम पीनम हां पीनम देन इट्स ओके. इट्स ओके पीनम उदरं यस्य सः. हां पार्ट 2 का नंबर 2 महत् तपः यस्य सः. नंबर 3 महत् मनः यस्य सः. नंबर 10 2 पार्ट 2 का नंबर पार्ट नॉट पार्ट 2. नंबर 2 पर्वतात् प्रजापतेः. नंबर 3 नंबर 4 हिमालयात्. नंबर 5 अंडात्. 11 1 तमः एकः प्रकृत्याः गुणः. Oh, that is not at all visible, Srinivas. How is it in camera? Okay, okay. Tamaha ekaha prakrityaha gunaha. Right. Number 2, dehi dehi nivasati. Number 3, arjunaha maha. Oh, mistake. Maha bahu riti. Maha bahu riti. Maha bahu riti ucchati. Maha bahu riti ucchati. Number 4, prakruti hi ishwarasya shakti hi. Number 5, rajaha prakrutiya vitiya guna. Vitiya guna. So, we have given some sentences. You can make your own sentences. Evam asmakam abhyasa. Trayo vimshaha abhyasa samaptaha. Idhari nutanaha slokaha. त्रिंशत्तमः श्लोकः श्रीनिवास पठ्यताम्. तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयं सुखसङ्घेन बध्नाति ज्ञानसङ्घेन चानघ. पदच्छेदं करोमि. तत्र सत्त्वं निर्मलत्वात् प्रकाशकम् अनामयं सुखसङ्घेन बध्नाति ज्ञानसंगेन च अनघ च
अनग चानग सवर्ण पद परिचय तत्र तद्दितांतम अव्ययम् सत्वम् निर्मलत्वात् प्रकाशकम् अनामयम् सुख संगेन बध्नाति ज्ञान संगेन च अव्ययम् अनघ इदानीम् आकांक्षां पद्ये संबोधनं किम् वाट् इस् दि अड्रेसिङ्ग् इन् दि पोयम् अनघ सिङ्ग्लेस् अनघ सिङ्ग्लेस् बध्नाति बैण्ड्स् फेटर्स् इति अर्थः हे अनघ किं कः गुणः बध्नाति ओ सिङ्ग्लेस् वन् What binds, what kim means kaha gunaha, what quality does bind the person? He anaga sattvam vadhnati. No, again he anaga is not necessary. The answer given. No, when he is asking a question, he anaga, I think, he anaga, kim badnati? Sattvam. Sattvam. Only sattvam badnati is okay. Ki drusham sattvam badnati? What type of sattva binds? Prakashakam sattvam. Prakashakam, luminous. Prakashakam is lustrous, na? Okay, that binds. Badnati binds. Then again, सत्वं केन बध्नाति बै वाट् डस् दि सत्व बैण्ड् दि पर्सन् सत्व बैण्ड्स् अ पर्सन् बै अटाच्मेण्ट् टु कम्फर्ट् सुखसङ्गेन सत्वं पुनश्च केन बध्नाति अगेन् सत्व बैण्ड्स् बै वाट् मीन्स् सत्व आल्सो बैण्ड्स् अ पर्सन् बै अटाच्मेण्ट् टु ज्ञान ज्ञानसङ्गेन We'll see what it is like. Then, sattvam kasmat karanat sukha sangena, jnana sangena cha badnati. Due to what reason sattva binds a person by due to attachment to sukha and jnana? Sattvam nirmalatvat sukha sangena, jnana sangena cha badnati. Sattva binds due to nirmalatva, due to the, you know, what is called? Purity, yeah. Due to being free from evil, nirmalatva, malarahityat. So, svachatvat, sattvam svachatvat badnati. Iti artaha vayam vashamaha artana api anvayartam patati. He anaga tatra prakashatam anamayam sattvam nirmalatvat sukasangena jnanasangena cha badnati. ओ सिंग्लेस वन अर्जुन तत्र देर प्रकाशकम अनामयम प्रकाशकम ल्यूमिनस अनामयम हार्मलेस यू कैन से और पीसफुल अनामयम नीरोगम यू कैन से पीसफुल हार्मलेस सत्व दैट इज सत्व क्वालिटी निर्मलत्वात् बिकॉज ऑफ इट्स प्यूरिटी स्फटिक मणिरिव निर्मलः निर्मलत्वात् दट् इस् वाट् आचार्यस् डिस्क्रैब्ड् निर्मलत्वात् सुखसङ्गेन ज्ञानसङ्गेन च बध्नाति अण्ड् इट् बैण्ड्स् मेन् बिकास् आफ् अटेच्मेण्ट् वित् सुख अण्ड् आल्सो ज्ञान सो फैनलि ज्ञान अण्ड् सुख हेव् टु बि डिस्कार्डेड् इट् सीम्स् पदार्थं पश्यामः अनघ सोरि हे निष्पापय अर्जुन इति तत्र त्रिषु गुणेषु तत्र मीन्स् इन् दोस् त्री क्वालिटी त्रिषु गुणेषु प्रकृत्याः त्रिषु गुणेषु सत्वं गुणः प्रकाशकं द्योतकं ज्ञानस्य द्योतकम् अनामयं निरोगम् अरोगं रोगरहितम् इस् देर् बट् अनामयं निरुपद्रवं हार्म्लेस् कामेण्टरी इस् देन् शान्तमिति
अर्थ अनामय मीन शांतम ऑल्सो दैट इज द मीनिंग गिवन देर देन निर्मलत्वात् कारणात् स्वच्छत्वात् स्वच्छत्वात् सुख संगेन संगत्या बाय अटैचमेंट टू दी हैप्पीनेस और कंफर्ट ज्ञान संगेन अगेन सेम अटैचमेंट टू दी नॉलेज बध्नाति अधि संजयति फेटर्स बाइंड्स संजयति अधि गृह्णाति निबध्नाति संस्कृतम श्रीनिवास भावार्थ निष्पाप अर्जुन तेषु त्रिषु गुणेषु सत्त्वगुणः ज्ञानस्य प्रकाशकः समग्र विकारैः रहितश्च अस्ति ओके ओके हे निष्पाप अर्जुन वेरी सिंपल वो सिनलेस अर्जुन तेषु त्रिषु गुणेषु अमांग दोस थ्री क्वालिटीज सत्वगुणः द सत्वगुण द प्रथमः गुणः सत्वगुणः ज्ञानस्य प्रकाशकः इट इज द इल्यूमिनेटर ऑफ नॉलेज समग्र विकारैः रहितश्च एंड इट इज विदाउट एनी ट्रेस ऑफ इविल इन इट विकार और एनी काइंड ऑफ डिसऑर्डर रहितश्च अस्ति इज देयर सः सर्वेभ्यः निर्मलः अतः सुखस्य संगत्या ज्ञानस्य च अभिमानेन जीवं बध्नाति सः सत्वगुणः दट सत्वगुण सर्वेभ्यः निर्मलः इज प्योर compared to all the three gunas rajoguna and tamoguna if you compare with so sarveshu trishu guneshu sarveshu nama kativa tatra gunaha santi trayeva gunaha teshu trishu guneshu ayam gunaha nirmalatvat nirmalah shuddhatvat tat swachhatvat nirmalah asti sarvebhyah nirmalah saha nama sattva gunaha atah therefore This being the pure among the three, among all the three, ataha therefore, sukhasya sangatya, because of attachment to comfort or happiness, jnanasya cha abhimanena, and jnana, if you have knowledge, then you have some abhimana, pride. Jivam vadnati, it binds the person. I think there are lot many confusion, lot of confusion in English. I would like to correct this universe. Of these sattva, okay, of these three understood sattva, being stainless is luminous and very good, is luminous and unobstructive. Free from evil is better, anamaya. Is luminous or and free from evil or free from disorder. Unobstructive is not sounding well here. It binds O sinless one, O sinless one, by creating attachment to happiness and attachment to knowledge. That is okay. Now I want this unobstructive to be corrected as free from disorder or free from evil. And put commas after binds O sinless one comma, then it becomes perfect. Nidarshanam vyakarnam shaha kativa amshaha ratrasanti kevalam yeka eva amsha abhyasa is following. Okay, sandhi chanaga dirgha sandhi samasaha chatvaraha anamayam आमयो दुःखम् आमयः दुःखम् रोगः दुःखम् तद्विरोधि सुखस्य अपि व्यञ्जकम् इति अर्थः निरामयम् मीन्स् आमयो रोगः दुःखम् तद्विरोधि अपोजिट् टु दट् देर्फोर् सुख Nirogi. When a man is without any disease, he is happy only. Happiness is there. So, anamaya. Amayasya abhava naitat purusha. Sukasangena. Sangaha. This is shashti. By that. Jnana sangena. Similarly. Jnana sangaha. Both are same. Anagha. Na agha.
अगह न अगह अनगह हे अनग अग मीन्स पाप कृदंतास ओनली वन प्रकाशकम प्रकाश धातु नूल अक फ्रॉम नूल यू गेट अक आदेश अक सो प्रकाशकम इट बिकम्स तदिदांतास ओनली टू तत्र तत् त्रल दट वी हैव ऑलरेडी कम निर्मलत्वात् निर इति उपसर्ग मल इति धातु त्व इति प्रत्यय सो निर्मलस्य भावः निर्मलत्वम् इट कैन ऑल्सो बी सेड निर्गतम मलम यस्मात् निर्मल फ्रॉम विच द इविल इज गॉन रिमूव्ड बट निर्मल दैट इज वुड बी डिफरेंट समास विग्रहवाक्य बट हियर तद्दितांत कारकास आर एक्सप्लेन्ड हियर सॉरी सत्वम सुख संगीन सत्वम ज्ञान संगेन वर्धन्ते तृतीय इज देयर कर्तृकरणयोः तृतीय करणार्थे इन द सेंस ऑफ इंस्ट्रुमेंटैलिटी वी यूज तृतीय सो संगेन क्रियापद विषये अवधेयम् बंध इति धातुः लट्लकारः सो फॉर्म्स आर गिवन हियर बध्नाति बध्नन्ति थः बध्नीत बध्नामि सो मोस्टली इट कम्स इन प्रथम पुरुष ओनली सो बध्नाति बध्नीतः बध्नन्ति दट शुड बी मेमोराइज्ड इदानीम् अभ्यास संख्या वर्तते चतुर्विंशति तमः 24 अगेन करेक्शन वी मेक हियर श्लोक पूर्णं तत् तत्र सत्त्वं निर्मलत्वात् प्रकाशकम् अनामयं सुखसंगेन बध्नाति ज्ञानसंगेन चामनः प्रदत्तानां पदानां प्रातिपदिकं लिखतः सत्त्वं सत्त्व ज्ञानसंगेन ज्ञानसंग प्रातिपदिक वुड बी बेस ज्ञानसंग अनघ देयर इज अ मिस्टेक हियर विसर्ग इज नॉट प्रिंटेड अनघः देन प्रातिपदिक वुड बी अनघ अनघ So please put visarga at this point, the third point, anagaha. Imagine it is there and you write in your books. Fourth, nirmalatvat. Nirmalatva. Then anamayam. Anamaya. The base would be anamaya. So evam dvitiyamshaha sampannaha, trutiyamshaha vigravakyam likata. Sukasya sangaha is given sukasangaha. अर्थसंगः इज इक्वल टू अर्थस्य संगः पुट एवरीवेयर षष्ठी दुष्टस्य संगः दुष्टसंगः रामसंगः रामस्य संगः शास्त्रस्य संगः शास्त्रसंगः धर्मस्य संगः धर्मसंगः सो दैट इज वेरी सिंपल वी विल नॉट रिपीट इट आल्सो फोर्थ यथोचितं योजय नो मैच निर्मलत्वात् अकारांत पुल्लिंग पंचमी एकवचन ओ माय गॉड दिस मिस्टेक्स आई हैव आल्सो नोटिस्ड बेटर वी मेक इट अ ई उ रु फॉर आवर कन्वीनियंस वी मेक अ ई उ रु सो निर्मलत्वात् इज उ अ ई निर्मलत्वात् इज ई या ई ज्ञान संगेन उ तृतीय अकारात पुल्लिंग तृतीय एकवचन ज्ञान संगेन उ एज पर अवर रीशेड्यूल उ देन अनघ अकारात पुल्लिंग संबोधन एकवचन या रु प्रकाशकम इज आ दैट इज देयर ऑलरेडी प्रकाशकम आ जस्ट रिपीट्स इन निर्मलत्वात् ई संग ज्ञान संगेन उ अनग रु प्रकाशकम आ ई उ रु वी हैव मॉडिफाइड दी आंसर्स बिकॉज सेम इज बीन प्रिंटेड हियर देन पंचमांशः श्लोकस्य अन्वयं पुरेत दट यू कैन डू षष्ठांशः
यथा निर्देशम श्लोकात् पदान् चित्वा लिखता होगी तत्र च अव्यय द्वयम् अस्ति तत्र श्लोके एकम् अस्ति अव्ययम् तत्र अन्यत् च इति तृतीयान्तं पदं वेरी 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 प्रोमिनेंटली फाउंड अत्यंतं सरलतया दृश्यते एते पदे दीज टू वर्ड्स आर् सीन वेरी वेरी प्रोमिनेंटली सुखसंगेन ज्ञानसंगेन इति क्रियापदम् एकमेव बध्नाति सो दैट इज डन ईजिली बध्नाति क्रियापदम् श्लोकानुसारं सप्तमांशः सत्यम असत्यम राइट और रॉन्ग यू कैन शो हियर सत्यम असत्यम सत्यम सत्वम ज्ञान संगेन देहिनं बध्नाति सत्यम सत्वम आमयम अस्ति न निरामयम अतः असत्यम सत्वगुणः निर्मलः भवति सत्यम अर्जुनः सपापः वर्तते असत्यम ज्ञानस्य संगः जीवं न बध्नाति असत्यम सो फर्स्ट वन सत्य सेकंड वन असत्य थर्ड वन राइट फोर्थ एंड फिफ्थ आर असत्यास देन अंतिमः प्रिय विषयः फेवरेट परवर श्रीनिवास बध्नाति बध्नाति इति एकवचनम् गुणाः देहिनं देहे बध्नन्ति बध्नन्ति इति यद्यपि अत्र एकवचनप्रयोगः दत्तः अस्ति बध्नाति इति गुणः गुणः देहि गुणः सत्त्वगुणः देहिनं देहे बध्नाति इति साधुवाक्यम् अनघ इति अर्जुनः अनघः अस्ति अथवा अन्यदेकं वाक्यं हे अनघ अर्जुन युद्धं कुरु इति अस्मदीयं वाक्यं हे अनघ अर्जुन युद्धं कुरु युद्ध्यस्व इति तत्र सांदर्भिकः अर्थः दि कॉन्टेक्चुअल मीनिंग इज तत्र मीन्स त्रिषु गुणेषु तेषु त्रिषु गुणेषु इति तेषु गुणेषु अदरवाइज तत्र मीन्स देयर बट हियर इन द कॉन्टेक्स्ट तत्र मीन्स देयर देयर मीन्स वेयर तत्र नाम कुत्र तेषु त्रिषु गुणेषु सत्वगुणः इति तत्र सत्वं निर्मलः गुणः तत्र सत्वं निर्मलः गुणः प्रकाशकः निर्मलः प्रकाशकश्च गुणः तत्र त्रिषु गुणेषु सत्वं निर्मलः प्रकाशकश्च गुणः यत्र योगेश्वरः कृष्णः तत्र यत्र पार्थो धनुर्धरः तत्र श्रीः दैट इज द फाइनल परीक्षण तत्र श्रीः व्हाट इज दैट फॉरगेटिंग विजयो भूतिर् ध्रुवा नीतिर् मतिर्मम एटसेट्रा फॉरगेटिंग समटाइम्स वी फॉरगेट व्हाट इज द फाइनल यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः श्रीः विजयो भूतिर् ध्रुवा नीतिर्मतिर्मम सो दट आल्सो इज रेडी मेड एनीवे अनामयम् अरोगम् इति सत्वम् अनामयम् गुणः सत्वम् अनामयम् गुणः च सुखेन सुखसंगेन ज्ञानसंगेन च बध्नाति
सत्वं सुखसंगेन ज्ञानसंगेन च बध्नाति। साधु वाक्यानि इदानीं लेखनीयमस्ति, मम कार्यमस्ति। ऐ थिंक् ऐ केन् रैट् फैव् ओन्ली न एय्त् पार्ट् एक्ससैज् नम्बर् 24 ब्लाक् ओन्ली ऐ टेक् सत्त्वगुण देहिनं देहे बध्नाति। What do you want to say? Listen. Mam Shronu. He anaga. Mam Shronu. Listen to me. You want to say that? Okay. Ka ga. तत्र त्रिषु गुणेषु सत्वम् अनामय। दिस विल टेक केयर ऑफ दैट आल्सो। ओवर देयर गागा, दिस इज गागा। Cha is the avyaya to be used. Kaka gaga. What is it? Chakara. Underlining we will do with the Satvam. Sukhasangena Jnana Sangena. Yeah, you said it. Satvam. I'm writing Sangena, easier way.
बदनाति यू कैन रीड वंस यस सर नंबर 8 का सत्व गुण देहिनां देहे बद्धनाति खा हिन अनघा माम श्रुणु गा एंड घा तत्र त्रिषु गुणेषु सत्वम अनामयम् ज्ञा सत्वम सुखसंगेन ज्ञानसंगेन च बद्धनाति पुरुषं बद्धनाति देहिनं बद्धनाति इति तत्र अवगतम् अत्र वयं स्थापयामः शुभं भूयात्।